श्रीमद् वाल्मीकिरामायणम् अरण्यकाण्डं चतुष्पञ्चाशः सर्गः। रावणेन नियमाना सीता ऋष्यमूकशिखरसुग्रीवादिवानरमध्ये आभरणगर्भ निजकौशेयोत्तरीय प्राक्षिपत्। रावणस् त्वरया लङ्कामेत्य निजान्तःपुरे सीतां संस्थाप्य रामवृत्तं जिज्ञासु निजभटान् जनस्थानं प्रति प्राहिणोत्। क्रियमाणा तु वै देही कञ्चिन्नातमपश्यति ददर्श गिरिशृङ्गस्थान् पञ्चवानरपुङ्गवान् तेषां मध्ये विशालाक्षि कौशेयं कनकप्रभम् उत्तरीयं वरारोह शुभान्याभरणानि च मुमोच यदि रामाय शंसेयुरिति भामिनी वस्त्रमुत्सृज्य तन्मध्ये निक्षिप्तं सह भूषणं सम्भ्रमातु दशग्रीवस्तत्कर्म च न बुद्धवान् पिङ्गाक्षस्तां विशालाक्षीं नेत्रैरणि अनिमिषैरिव विक्रोशन्तीं तदा सीतां ददर्शु वानरोत्तमाः स च पम्पामतिक्रम्य लङ्कामभिमुखः पुरीं गगाम मैथिलीं गृह्य रुदतीं राक्षसेश्वरः तां जहार सुसंहृष्टो रावणो मृत्युमात्मनः उत्सङ्गेनैव भुजङ्गीं तीक्ष्णदंष्ट्रां महाविशां वनानि सरितशैलान् सरांसि च विहाय सा सक्षिप्रां समतीया स शरश्चापादिवच्छतु स्युतः तिमिन कणिकेतं तु वरुणालयमक्षयं सरितां शरणं गत्वा समतीयाय सागरं सम्भ्रमात् परिवृत्तोर्मि रुद्धमीनमहोरगः वैदेह्यां ह्रियमाणायां बभूव वरुणालयः अन्तरिक्षगता वाचः समृज्जुश्चारणास्तथा एतदन्तो दशग्रीव इति सिद्धास्तदा ब्रुवन् स तु सीतां विचेष्टन्तीम् अङ्केनादाय रावणः प्रविवेश पुरीं लङ्कां रूपिणीं मृत्युमात्मनः सोऽभिगम्य पुरीं लङ्कां सुविभक्तमहापताम् संरूढकक्ष्यां बहुलां स्वमन्तःपुरमाविशत् तत्र रामसीतापाङ्गीं शोकमोहसमन्वितां निदते रावणसीतामयो मायां इवासुरीम् अब्रवीच्छ दशग्रीवः पिशाचीर्घोरदर्शनाः यथा नैनां पुमान् श्रीवा सीतां पश्यत् असम्मतः मुक्तामणि सुवर्णानि वस्त्राण्याभरणानि च यद्यदिच्छेते तदैवात्या देयं यच्छन्दतो यथा याच वक्ष्यति वै देहीं वचनं किञ्चिदप्रियम् अज्ञानाद्यपि अदिवा ज्ञानान्न तस्य जीवितं प्रियं ततोक्त्वा राक्षसीस्तास्तु राक्षसेन्द्रः प्रतापवान् निष्क्रम्य अन्तःपुरा तस्मात् किं कृत्यम् इति चिन्तयन् ददशाष्टौ महावीर्यान् राक्षसान् पिशिताशत्नान् स तान् दृष्ट्वा महावीर्यो वरदानेन मोहितः उवाच तान् निदं वाक्यं प्रशस्य बलवीर्यतः नानाप्रहरणाः क्षिप्रं मितो गच्छत सत्वराः जनस्थानं हतस्थानम् भूतं पूर्वं खरालयं तत्रास्यतां जनस्थाने शून्ये निहत राक्षसे पौरुषं बलमाश्रित्य त्रासमुत्सृज्य दूरतः
बहुसैन्यं महावीर्यं जनस्थाने निवेशितं सदूषणकरं युद्धे निहतं रामसायकैः। तत क्रोधो ममापूर्वो धैर्योपरिवर्धते वैरं च सुमहज्जातं रामं प्रति सुदारुणं निर्याययितुमिच्छामि तच्च वैरं महारिपोः न हि लप्स्याम्यहं निद्रा महत्वा संयुगे रिपुं तं त्विदानीमहं हत्वा करदूषणघातिनं रामं शर्मोपलप्स्यामि धनं लब्ध्वैव निर्धनः जनस्थाने वसद्भिस्तु भवद्भिः राममाश्रिता प्रवृट्टतिरुपनेत्यात्मा नेतव्या किं करोतीति तत्त्वतः अप्रमाता च गन्तव्यं सर्वैरेव निशाचरैः कर्तव्यश्च सदा यन्नो राघवस्य वधं प्रति युष्माकं तु बलं ज्ञातं बहुशोरणमूर्धनि अतश्चास्मिन् जनस्थाने मया यूयं निवेशिताः ततः प्रियं वाक्यमुपेत्य राक्षसा महार्यमष्टावभिमाद्य रावणं विहाय लङ्कां सहिता प्रतस्थिरे यतो जनस्थानमलक्ष्य दर्शनः ततस्तु सीतामुपलभ्य रावणः सुसम्प्रहृष्ट परिगृह्य मैथिलीं प्रसज्य रामेण च वैरमुत्तमं बभूव मोहान्मुदितः स रावणः। इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे चतुष्पञ्चाशः सर्गः।